परब्रह्मणे नमः। श्रीमद्भगवद्गीता अथ द्वादशोऽध्यायः भक्तियोगः। अर्जुन उवाच एवं सततयुक्ताये भक्तानां पर्युपासते तत्क्षणमदिदेशम् अव्यक्तं सत्यतेजसा अव्यक्तानि हि दुःखम् एव विद्धि प्रकाशति। मय्यावेशानमो एवं नित्ययुक्ता भासते सद्दयं परियोवेगं सोगे मे युक्ततमः। मय्यावेशमनो एवं नित्ययुक्ता भासते सद्दयं परियोवेगं सोगे मे युक्ततमः। मय्यावेशमनो एवं नित्ययुक्ता भासते सद्दयं परियोवेगं एतत्क्षणमदिदेशम् अव्यक्तं परिपालसे सर्वत्रगमचिन्त्यं च भूतस्थनमचलं दूरं संनियमे प्रियग्राम सर्वत्र समबुद्धयः ते भवन्ति ममामेव सर्वभूतहिते रताः। ते सोऽरिकथास्य स अव्यक्ततेजसा अव्यक्तानि हि दुःखम् एव विद्धि सो सर्वाणि कर्माणि मयि सन्न्यस्य मध्याः अनन्येन योगेन मां ध्यायन्तः उपासते संसवत्तु संसारसागरा भवमिव चिरपादि मय्यावेशते तथा मय्येवादस्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अपभूतं न संशयः असंचितो न शक्नोति अभ्यासेभ्यो अभ्योऽसि मदानि कर्माणि कुर्वन् अभ्यासेभ्यो